व्यक्तित्व परिचय श्री रामकृष्ण परमहंस श्री रामकृष्ण परमहंस भारतस्य महान तपस्वी आध्यात्मिक गुरुः विचारकः च आसीत्। बंगाल प्रदेशे जातस्य एतस्य महापुरुषस्य बाल्यकाल्यस्य नाम गदाधर चट्टोपाध्यायः आसीत्। सः ईश्वरप्राप्तेः कृते कठोर साधनां कृतवान्। सः दक्षिणेश्वर काली मंदिरस्य मुख्य पुरोहितः आसीत्। सः काली मातुः महान उपासकः आसीत्। एवं उच्यते यत् सः काली मातुः साक्षात् दर्शनं कृतवान् इति। स्वामी विवेकानंदः रामकृष्णस्य प्रियः शिष्यः आसीत्। सः विश्वाय धर्मस्य मार्गं दर्शितवान्। सः जातिवादः धार्मिकपक्षपातः इत्येतेषां विरोधी आसीत्। तेन प्रदत्ता शिक्षा अद्यापि अस्माकं मार्गदर्शनं करोति।